श्रीदत्तात्रेयवज्रकवचम्। श्रीगणेशाय नमः। श्रीदत्तात्रेय नमः। ऋषि उवाच। कथं सङ्कल्पसिद्धिः स्याद्वेदव्यासकलौ युगे धर्मार्थकाममोक्षाणां साधनं किं मुदाह्यतम्। व्यास उवाच। शृण्वन्तु ऋषया सर्वे शीघ्रं सङ्कल्पसाधनं सक्रोदोच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम्। रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। देव उवाच। देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशः। तन्त्रजालान्यनेकानि मया त्वत्ताश्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम्। इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरा करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्ध वृषमारुह्य गम्यते इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः। ययो भूमण्डलं दृष्टं गौर्या चित्राणि दर्शयन् क्वचित् विन्ध्याचलप्रान्ते महारण्ये सुदुर्गमे। तत्र व्याहन्तु मायान्तं भिल्लं परशुधारिणं वध्यमानं महावाघ्रं नखदंष्ट्राभिरावृतम्। अतीव चित्रचारित्र्यं वज्रकायसमायुतम् अप्रयत्नमनायासं खिन्नं सुखमास्थितम्। पलायन्तं मृगं पश्चात् व्याघ्रो भीत्या पलायितः। एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम्। पार्वती उवाच। किमाश्चर्य किमाश्चर्यमग्रे शम्भो निरीक्षताम् इत्युक्ता स तथा शम्भु दृष्ट्वा प्राह पुराणित। शङ्कर उवाच। गौरी वक्ष्यामि ते चित्रं वाड्मनसगोचरम् अदृष्टपूर्वभस्माभिः नास्ति किञ्चिन्न कुत्रचित्। मया सम्यक् समासेन वक्ष्यते शृणु पार्वती। अयं दूरश्रवा नाम भिल्ला परमधार्मिका। समित्कुशप्रसूनानि कन्दमूलफलादिकम्। प्रत्यहं विपिनं गत्वा समादाय प्रयासतः। प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति ते अपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनः। दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदं स्मरत सिद्धं दत्तात्रेयं दिगम्बरम्। दत्तात्रेया स्मरतृग्रामी चेतिहासं परीक्षितुं तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेया समुत्थितः। तं दृष्ट्वाश्चर्यतोषाभ्यां दलादन महामुनिः सम्पूज्याग्रे निषीदन्तं दत्तात्रेयमुवाचतम्। मयोपहुता सम्प्राप्तो दत्तात्रेय महामुने स्मरत्रोगामी त्वमीतेतत् किं वदन्ति परीक्षितुम्। मयाध्य संस्मृतोऽसि त्वं पराधं समस्व मे दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीसृषि। अभक्त्या वा सुभक्त्या वा या स्मरेन्मामनन्यधि तदानीं तमुपागत्य ददामि तत्पथि स्थितम्। दत्तात्रेयो मुनिं प्राह दलादन मुनीश्वरं यदिष्टं तद्वृणीष्वं त्वं यत् प्रातोऽहं त्वया स्मृतः। दत्तात्रेयं मुनि प्राह मया किमपि नोच्यते क्वचित्ते तत्स्थितं तन्मे प्रयच्छ मुनिपुङ्गव। श्रीदत्तात्रेय उवाच। ममास्ति वज्रकवचं गृहाणेत्यवदन्मुनिं तथेत्यगीकृतवते दलादनमुनये मुनिः। स्ववज्रकवचं प्राह ऋषिच्छन्दापुरासरं न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमन्त्रस्य। हमारा ईश्वर अनुभूति चैनल का यह वीडियो आप सबको अच्छा लगा तो ज़रूर सब्सक्राइब, लाइक और शेयर करें और बेल आइकॉन प्रेस करें ताकि हमारे आने वाले सभी नए वीडियो का आप सबसे पहले आनंद ले सकें। धन्यवाद।